कृपया। ॐ वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवादः महोदय। अस्तु, वयं गतसप्ताहे सतिसप्तमी इत्यस्य विषये पठितवन्तः। तस्य विषये प्रश्नाः सन्देहाः सन्ति वा? लक्ष्मी महोदय, सतिसप्तमी कदा उपयुज्यते? द्वे कर्ता द्वे कर्म क्रियापद च स्तः द्वे अपि अनस्पेसिफाइड टाइम मम सखी सप्तवादने आगच्छति या मध्याह्नकाले तत्र समयः स्पेसिफै न भवति। तत्र सतिसप्तमी तत्र सतिसप्तमी उपयुज्यते। कीदृश कथम् उपयुज्यते? कथं हौ द्वे अपि सप्तमी विभक्ति में प्रयोगं भवति। सत्यं। तत्र क्रियाद्वयमस्ति। एकं ज्ञापकक्रिया अनन्तरं ज्ञाप्यक्रिया भवति। द्वयोः मध्ये सम्बन्धः अस्ति वा? सम्बन्धं नास्ति। नास्ति वा? एकं that kriya will specify what the other kriya is doing. समयः सूचयति। समयः सूचयति। कदा एका क्रिया भवति इति अन्या क्रिया इति सूचयति। तदेव द्वयोः मध्ये सम्बन्धः। उत्तमम् उत्तमम्। सुधा महोदय, उदाहरणं वदतु। कोऽपि उदाहरणं ददातु। यदा माता रोटिकां पचति तदा शिशुः क्रीडति। उत्तमम्। मातरि रोटिकां पचति, शिशुः क्रीडति। उत्तमं। तत्र किं पदं सप्तमी विभक्त्याम् अस्ति? मातरि पचति। मातरि, माता इति सप्तमी विभक्ति। मातरि। पच धातोः सप्तमी रूपं किं तत्र? पचति, पचतोः, पचत्सु। पचति, पचतोः, पचत्सु। कीदृशं पदमस्ति तत्? पचति इति कीदृशं पदमस्ति?
it should be pachati is saptami तत्र pachan तस्य प्रातिपदिकं किम्? pachanto pachan pachan pachantau pachanti अतः प्रातिपदिकं किम्? pachan पचन् वा? pachat पचत् pachat pachat उत्तमम्। एका क्रिया प्रायः तवतु प्रत्यये भवेत्, त प्रत्यये भवेत्, नो चेत् शत्रु वा शानच् मध्ये भवेत्, तस्याः सप्तमी विभक्तिरूपम् उपयोगं करणीयम्। यः सा क्रिया करोति तस्य कर्तुः अपि सप्तमी विभक्तौ रूपं भवति। उत्तमम्। यदि क्रियापदं द्विवचने वा बहुवचने अस्ति चेत् कर्तृपदमपि द्विवचने वा बहुवचने अपि भवति। तत्र विकल्पेन किमपि पदं वयम् उपयुज्यामः। तत् पदं किं हर्ष महोदय? कर्मपदं? कर्मपदं तु सर्वदा भवेत् इति न अहं पुनः वदामि। ओके। वाक्यं सति सप्तमी मध्ये अस्ति इति सूचयितुं किं पदम् उपयुज्यामः? सति शब्द। सति इति शब्दस्य उपयोगं कुर्मः। सो एकवचने सति, द्विवचने सतोः, and बहुवचने सतीषु सत्सु। तस्य लिङ्गं किम्? लिङ्गम् इस् पुल्लिङ्गम्। पुल्लिङ्गं। रुक्मिणी महोदय, स्त्रीलिङ्गे किं भवति? सत्यां, सत्योः, सतीषु। सतीषु। राजश्री महोदय, नपुंसकलिङ्गे किं भवति? नमस्ते महोदय। सती, सति, सतोः, सत्सु। पुल्लिङ्गवत्। सत्यां, वदतु। न सारी महोदय, अहं चिन्तितवती स्त्रीलिङ्गरूपम् अपि वदन्। सत्यां, सत्योः, सतीषु। सतीषु। उत्तमम्। वयम् एकं भगवद्गीतायाः श्लोकम् इतः पूर्वं पठितवन्तः। दृश्यते वा? रोहिणी महोदय, कृपया श्लोकं पठतु। नमस्ते महोदय। नमस्ते। अद व्यवस्थितान् दृष्ट्वा दार्द्राष्टान् कपिध्वजः प्रवृत्ते शस्त्र संपाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्य इदमाह महीपते। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह महीपते। एतत्तु सञ्जयः धृतराष्ट्रं वदति। किं वदति?
यस्मिन् समये अर्जुनः कौरवान् पश्यति तदा सः धनुः उत्थाय तत्र युद्धं कर्तुं सिद्धम् अभवत् इति वदति। स्मरति वा श्लोकं? वयं दृष्टवन्तः इतः पूर्वम्। कः स्मरति श्लोकं? कोऽपि स्मरति वा कक्षायां? We have seen this. We have done Anvaya also of this. आं महोदय। वदतु। Did अत्र सति सप्तमी इति रूपे प्रवृत्ते शस्त्रसम्पाते पदद्वयम् अस्ति। प्रवृत्ते इत्युक्ते किम्? प्रवृत्ते शस्त्रसन्धानं प्रवृत्तं मीन्स् सिद्धम् अभवत् इति। शस्त्रसम्पाते इत्युक्ते शस्त्रस्य सन्धानं कर्तुं कृत्वा धनुः उत्थाय पाण्डवः ऋषिकेशं तदा वाक्यम् इदं तृतीयं वाक्यं त्यजतु। अत्र केवलं प्रथमं द्वितीयं वाक्यं स्वीकुर्मः। अत्र कस्य विषये अस्ति? अर्जुनः शस्त्रसम्पादनं कर्तुम् उद्यत अस्ति, सिद्धमस्ति, धनुः उत्थानं करोति। पाण्डवः इति अर्जुनः अस्ति, कपिध्वजः अपि अर्जुनः अस्ति। उत्तमम्। अत्र शस्त्रसम्पाते प्रवृत्ते पदद्वयं सतिसप्तम्याम् अस्ति। किमर्थमस्ति? द्वयोः क्रियायां समयः इंटरडिपेंडेंट अस्ति। कीदृशः डिपेंडेंस अस्ति? आङ्ग्लभाषायां वदामि। वदतु। When at the time he was collecting his shastras, at the same time he was being ready for the yuddham. उत्तमम्। कदा अर्जुनः शस्त्रसम्पातं कृतवान्? युद्धसमये, नो चेत् रणरङ्गे, नो चेत् प्रवृत्ते, 8 वादने वा 9 वादने वा एवं न। यदि वयं द्वितीयं वाक्यं यदा तदा उपयुज्य पुनः लेखितुम् इच्छामः, कथं लेखिष्यामः? श्लोकं प्रथमं द्वितीयं वाक्यं यदि वयं सतिसप्तमीं विहाय यदा तदा उपयुज्य पुनः लेखितुम् इच्छामः, कथं? यदा अर्जुनः शस्त्र संपादितवान्, शस्त्र संपादितवान् प्रवृत्तिवान् आसीत्, तदा ऋषिकेशं तदा वाक्यं वदति।
अहम् एकं दर्शयामि। अत्र 28 इत्यस्मिन् स्लैड् मध्ये वयं यदा तस्य अन्वयरचनां कृतवन्तः सर्वम् अत्र दृश्यते। एकवारं तस्य अन्वयक्रमं पश्यतु, दृष्ट्वा पुनः यदा तदा उपयुज्य कथं लेखनीयम् इति सूचयतु। न कर्तुं शक्नोमि। कोऽपि प्रयत्नं करोतु, कर्तुम् इच्छति वा? अहं महोदय करोतु, प्रयत्नं करोतु। यदि कपिध्वजः धनुः उद्दितवान् तदा what's the next sentence? तदा ऋषिकेशं वाक्यम् अहं क्लू ददामि। Can I try? ओके मधुमती महोदय प्रयत्नं करोतु। यदा पाण्डवः धार्तराष्ट्रान् दृष्टवान् तदा प्रवृत्ते शस्त्रसम्पाते यदा प्रवृत्ते शस्त्रसम्पाते सति एकक्षणं पाण्डवः धार्तराष्ट्रान् एकक्षणं we are trying to remove the sati saptami. So the sati saptami came because there was some yada tada, and when we converted that to sati saptami, these two became in saptami vibhakti. So when they saw he got the arms together when he saw satyam. So when you do yada tada, these won't be in sati saptami, right? We are trying to remove the sati saptami. So yada pandavaha dhartarashtraन् पश्यति दृष्टवान् तदा अर्जुनः शस्त्रः सम्पादनं कृतवान्. Almost there. So these two are in saptami vibhakti. If they were not in saptami vibhakti, what would it be? So I will show you the ekakshanam Rajeshri Mahoday. अत्र पश्यन्तु, गतसप्ताहे वयं दृष्टवन्तः यदा शिक्षकः वदन् आसीत् तदा छात्राः श्रुतवन्तः. सो शिक्षके वदति छात्राः श्रुतवन्तः इति सति सप्तमी रूपं. सो शिक्षके became is in saptami vibhakti. It became शिक्षकः. Vadati became vadan because vadati is the sati saptami form of vadan. So that is the clue. Rajeshri Mahoday, bhavati vadati. Can we use the other one? Can we use shastras yada shastra sampatam pravrittam? कपिध्वजः पाण्डवः व्यवस्थितान् धार्तराष्ट्रान् दृष्ट्वा
किमपि अवदत् दृष्टवान् व्यवस्थितान् धार्तराष्ट्रान् दृष्टवान् अतः च वाक्यं ऋषिकेशम् आह. So why are these two in Ditya Vibhakti? Why did you say Pravrittam and Shastra Sampatam? Would they be in Ditya No, Vibhakti? I thought we can use ta pratyaya. Satyameva, but why in Ditya Vibhakti? Yada, because Pandavah Kapidwajah is Pratama. And He is the Karta. Who's Pravritta there? Who became ready? Arjuna. And Shastra Sampata. Who is Shastra Sampata? Who has the Shastras in his hand? He, Arjuna himself. It is so they are also in Prathama Vibhakti only. Oh, okay. Okay. पुनः प्रयत्नं करोतु. यदा कपिध्वजः पाण्डवः प्रवृत्तः शस्त्रसम्पातः प्रवृत्तः तदा व्यवस्थितान् राष्ट्रान् दृष्ट्वा धनुः उद्यम्य दृष्ट्वा अथवा दृष्टवान् तत्र समापयं कुर्मः. अनन्तरं सः धनुः उद्यम्य ऋषिकेशं किमपि अवदत्. एवं कर्तुं शक्नुमः. यदा शस्त्रसम्पातः प्रवृत्तः अर्जुनः पाण्डवः कपिध्वजः अभवत्. यदा कपिध्वजः पाण्डवः शस्त्रसम्पातः प्रवृत्तः अभवत् तदा व्यवस्थितान् धार्तराष्ट्रान् दृष्टवान्. To put it, to make it simpler, if we cut off the vakyam up to here, एवं वक्तुं शक्नुमः वा न वा? So when the Pandava who has Hanuman on his flag became ready with shastras in his hand, then he saw the assembled Kauravas. Iti arthaha. Is that correct or not? Mahodaya. So that is how it started out. That is what the Kavi wanted to say, and then he used Sati Saptami to do it another way. Avagatam va na va? Prashnaः सन्ति वा? पृच्छन्तु. Avagatam Mahodaya. उत्तमम्. Can we use Shatru here? प्रयत्नं करोतु. कथं प्रयत्नं करोतु? Pravrittah Shatru will be Vrittah. हम ना जानामि महोदय. So I think Shatru form of. So look at another way. Pravritte. So what is the what could have been the prior form? Ta, right? The form only is possible. Yeah. The form is only better. That is what we saw. Gate, right? Gataha, gata, gatam. So it started out being pravrittaha, and when it changed to Sati Saptami, it became pravritte. Shatru upayujya api kartum shaknumaha. We just have to find the Shatru rupam for that dhatu. Bhavati. So whatever that equivalent form of Shastru Sampata and Pravritta in Shatru rupam, we can use that also. Why not? Okay, let's look at another two shlokas
we have done the Anvaya Rachana of these two in Lata class. These are from Sankshepa Ramayana. Harsha Mahoday, कृपया पठतु प्रथमं श्लोकम्. आम्. चित्रकूटं गते रामे पुत्रशोकातुरस्तदा राजा दशरथः स्वर्गं जगाम विलपन् सुतम्. अत्र सतिसप्तम्यां पदद्वयं किम् अस्ति? गते रामे. गते रामे. यदा तदा उपयुज्य प्रथमं वाक्यस्य श्लोकस्य अर्थः कः? When Ram went to Chitrakoot, then Putra Sukatur, Raja Dashrath, went to Swargam. Uttamam. When Rama went to Chitrakutam, Dasharatha became Putra Shokatura. He was missing his son terribly. Then crying Vilapan Dukkham Kurvan Saha Swargam Gatavan. Vilapan Shatru Pratyaya. So as he was crying, he went to Swargam. So when did Dasharatha go to Swargam? When Rama went to Chitrakutam. Yadi vayam sati saptami iti upayujyam na kartum ichchamaha katham lekhishyamaha. Yada gataha Ramah Chitrakutam. Yada Rama Chitrakutam gataha. Ramah Chitrakutam gataha. Tada Putra Shokaturah Raja Dashratha Swargam Jagam. Uttamam. Putra Shokaturah. Atra tada is already given. Putra Shokaturah Raja Dasharatha Swargam Jagama. Sutam Vilapan. So we'll not use this for now because they don't add extra meaning here. So is this clear for everybody? How we got from this to this? Mahodaya. Tavatu can also be used. Katham. Gatavan can also be used. Satya. Yada Ramaha Chitrakutam Gatavan tada Putra Shokaturah Raja Dasharatha Swargam Jagama. Satyam. Gatavan can also be used. The only reason we said Gataha because the Sati Saptami form is Gate. That's the only reason. Yadi atra Gati asti chet Gatavan iti upayujyam kartum shaknumah. But technically this is not wrong. Artham tu samanameva. Avagatam sarvebhyah. Sudha Mahoday. Etat karotu. Pathatu prathamam. गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः. स्मरति वा एतत् श्लोकं भवति? अर्थं किम् अस्ति तस्य? गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामः तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनम् एकाग्रः दण्डकान् प्रविवेशः.
प्रविवेश ह हा उत्तमम् गते तु भरते once Bharata left, Shriman Satyasandho Jitendriyaha is विशेषण we are describing Visheshanani. Ramaha to Punaralakshya, he again looked at the Nagarasya Janasya cha. Tatra Agamanam Ekagraha Dandakan Pravivesha ha. अत्र विसर्ग नास्ति प्रविवेश एवं Ha. Pravivesha ha. So आङ्ग्लभाषायाम् अर्थं किं प्रथमं वदतु after Bharata left, Sri Rama, Satyasandha Jitendriya Sri Rama, Punaralakshya. Alakshya is to look at. The Nagarasya and Janasya, all the people who had come behind him, Tatra Agamanam Ekagraha. He didn't want them to forget about that. That for our context, it's not relevant. Kim krutavan tada? Dandakan Pravivesha. He entered the Dandakaranya. Uttamam. So, at the time of Bharata's leaving or when Bharata left, Rama, seeing all the Nagarajanas, he went to Dandakaranya. That's the base meaning. Mahodaya. Idanim Nishkasayatu. Sati Saptamim Nishkasayatu. Yada Bharataha Gataha Tada Shriman Satyasandho Jitendriyaha Yadha Bharataha Gataha Tada Ramaha Dandakan Pravivesha. That's the base vakyam. Everything else is adding extra meaning. Evam kartum shaknumaha va? Mahodaya. Artham samanameva kila? Artham samanameva. Tada Ramaha Dandakan Pravivesha. So, Gate Bharate. So, if you want to convert only this vakyam, not the entire shloka, just this vakyam, how would you write it in Sati Saptami? I'll remove Yada and Tada. And the second part of the sentence need not be touched. So, no, just this one. Just this one. Yeah. Bharate, Gate Bharate or Bharat. Sorry. Bharate. Ramaha Rame. Bharate Gate. Ramaha Dandakan Pravivesha. That's all. Simple. So this is what the shloka is trying to say, and they are adding extra meaning depending on the sandarbha. Extra padas. Avagatam, is this clear to everybody? Avagatam. Avagatam, Uttamam. Sati Saptami is very easy as long as we know that one Kriya is defining the time of the other Kriya and recognizing the Saptami Vibhakti Rupas and essentially Yada Tada is the underlying context there. अस्तु अन्ये प्रश्नाः सन्ति वा सति सप्तमी इत्यस्य विषये अस्तु नो चेत् अग्रे सरामः वयम् एतत् सुभाषितं कृतवन्तः किल करेश अनन्तरं सुभाषितं कुर्मः
लक्ष्मी महोदय पठतु। आम् महोदय। फलं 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 मलं फलं मल फलं फलमलम् अशनाय फलमलमशनाय स्वादु पानाय तोयं क्षितिरपि शयनार्थं वाससे वल्कलं च नवधनमधुपानभ्रान्त सर्वेन्द्रियाणाम् अविनय मनुमन्तुं नोत्सहे दुर्जनानाम्। उत्तमं। प्रथमं पदं पुनः पठतु। एतत् पदं फलमलमशनाय। अशनाय नत्वं न नकारः एव। एतत् पदं पुनः पठतु। अविनयमनुमन्तुम्। अविनयम् अनुमन्तुम्। अनुमन्तुम्। सम्पूर्णं सुभाषितं पुनः पठतु। फलमलमशनाय स्वादुपानाय तोयं क्षितिरपि शयनार्थं वाससे वल्कलं च नवधनमधुपानभ्रान्त सर्वेन्द्रियाणाम् अविनयमनुमन्तुं नोत्सहे दुर्जनानाम्। उत्तमं। फलमलम् अशनाय स्वादु पानाय तोयं क्षितिरपि शयनार्थं वाससे वल्कलं च नवधनमधुपानभ्रान्त सर्वेन्द्रियाणाम् अविनयमनुमन्तुं नोत्सहे दुर्जनानाम्। सुलभमेव अर्थम्। अत्र तस्मात् पूर्वं कोऽपि अवगच्छति वा श्लोकं किं वदति इति? खादितुं फलम् अलम्। अलम् इत्युक्ते इनफ्, पर्याप्तं। पर्याप्तं। पानाय जलम् अलम् अस्ति। पानाय इत्युक्ते पिबतुं पातुं पातुं शयनं कर्तुं भूमिः अलम्। धर्तुं वृक्षत्वक् अलम्। अहं दुर्जनानां नूतनधनस्य आगन्तुं मदं न सहनं करोमि। अस्तु। अत्र कोऽपि व्यक्तिः अस्ति, तस्य कृते धनम् अधिकरूपेण आगच्छति। तत् दृष्ट्वा सः मदम् अनुभवति। मदम् इत्युक्ते व्यामोहम्, अहङ्कारः। तत् दृष्ट्वा नूतनं धनम् अधिकं धनं दृष्ट्वा अहङ्कारं प्राप्तवान्। अतः सः कस्य कृते कवेः कृते अविनयं प्रदर्शयति। कविः तत् दृष्ट्वा कविः वदति, मम कृते केवलम् अहं साधुजीवनं करोमि, खादनाय केवलं फलम् आवश्यकं मम कृते। यदि अहं पातुम् इच्छामि जलमेव पर्याप्तं। यदि अहं निद्रां कर्तुम् इच्छामि तदा अहं भूमौ शयनं करोमि। यदि अहं
किमपि धर्तुम् इच्छामि तदा किमपि धारयामि मम कृते किं वदामि नूतनं वस्त्रं न आवश्यकम् अतः अहं सरलं जीवनं यापयामि अतः अहं नूतनधनस्य धनं दृष्ट्वा यः कोऽपि मदम् अहङ्कारं प्रदर्शयति तम् अहं न स्वीकरोमि तस्य अवमानम् अहं न स्वीकरोमि उत्तमम् सर्वेभ्यः अवगतं वा अर्थम् पदविच्छेदं करोतु महोदय सन्धिकार्यमपि करोतु फलम् अल्लम् अशनाय स्वादुपानाय तोयं क्षितिः अपि विसर्गरेफा शयनार्थं वाससे वल्कलं च नवधनमधुपानभ्रान्त सर्व इन्द्रियाणां गुणसन्धिः अविनय अनुमन्तुं न उत्साहे गुणसन्धिः दुर्जनानां वल्कलं शयनार्थं तोयम् अनुस्वारसन्धिः अत्र अनुमन्तुं पदविच्छेदं पुनः वदतु अविनयम् अनुमन्तुं अविनयम् अनुमन्तुम् अत्र न उत्साहे उत्साहे न उत्साहे उत्तमं फलम् अलम् अशनाय स्वादुपानाय तोयं क्षितिः अपि शयनार्थं वाससे वल्कलं च नवधनमधुपानभ्रान्त सर्वेन्द्रियाणाम् अविनयम् अनुमन्तुं न उत्साहे दुर्जनानां क्षितिः अपि विसर्गरेफादेश न उत्साहे गुणसन्धि उत्तमम् अत्र सर्वेन्द्रियाणां तत्रापि गुणसन्धि वक्तुं शक्नुमः अत्र च अनुस्वारसन्धिः अस्ति उत्तमम् व्याकरणांशान् करोतु आम् फलम् अकारान्त नपुंसकलिङ्ग प्रथम एकवचनं प्रातिपदिकं किम् फलं फलं वा फल अल्लम् अव्ययम् अर्थः कः अशना अल्लं पर्याप्तं अशनाय एकक्षणम् अलम् इति किमपि अन्यस्मिन् पदे अपि दृश्यते अग्नेः अन्यं पर्यायपदं किम् अस्ति अनलः अनलः इत्युक्ते not enough. How much ever you give, it will go on taking. उत्तमम् अन् अलः अन् अलम् तस्य किमपि अलं नास्ति तत् अग्निः सर्वं खादितुं सर्वदा आरब्धः एव तस्य कृते किमपि अलं नास्ति अन् अलं पर्याप्तम् अनलं न पर्याप्तम् अग्रे वदतु अशनाय अकारान्त नपुंसकलिङ्ग चतुर्थी एकवचनं भोजनाय खादनाय प्रातिपदिकमपि वक्तव्यम् अयो अस्तु महोदय अशन इत्युक्ते अशन भोजनाय खादनाय अशनम् इत्युक्ते भोजनम् स्वादु उकारान्त नपुंसकलिङ्ग एकवचनं प्रथम एकवचनं स्वादु
अर्थं किम्? पर्याप् तं न जानामि महोदय। स्वादु इत्युक्ते किं, कोऽपि वदतु? स्वीट् टेस्ट्। Taste. Swadishtam. Madhuram. मधुरं, मधुरम्, ओके। स्वादिष्टं। अग्रे? पानाय अकारान्त नपुंसकलिङ्ग चतुर्थी एकवचनं पानशब्द। पानकाय पातुं तोयं अकारान्त नपुंसकलिङ्ग प्रथमा एकवचनं तोयशब्दः। जलम् अप्पु पानीयम्। क्षितिः स्त्रीलिङ्ग इकारान्त प्रथमा एकवचनं क्षिति शब्द। भूमिः पृथ्वी। अपि अव्ययम्। शयनार्थम् अकारान्त नपुंसकलिङ्ग चतुर्थी एकवचनं शयन शब्दः। निद्रार्थम्। शयनशब्दः वा? कथं? प्रातिपदिकं शयन कथं भवति? शय वा? No, you tell me. Shayanartham, you said, what vibhakti you said? चतुर्थी विभक्ति। So, किमर्थं चतुर्थी? So fine. So what is Shayana in Chaturthi? What is the Chaturthi vibhakti rupam of Shayana? शयने शयनं वा? So Shayana यदि नपुंसकलिङ्गं पदम् अस्ति, it is like phala. What is the Chaturthi vibhakti rupam of phala? रामाय, फलाय, शयनाय. So it is shayanartham. So can the pratipadikam be shayana or is it something else? फल शयनाय. शयना फलाय महोदय. So शयनाय. Shayana, Palaya, Pala is the Pratipadikam. So Shayanaya, Shaya. So Parantu atra Shayanaya iti nasti. Shayanartham asti. So what is the Pratipadikam? So it cannot be Shayana. Napumsakaling. Not Shaya? like that. Not like that. You said so this is Napumsakalingam padam. So if it is Chaturthi Vibhakti Ekavachanam, it should end in Aya. When does a Napumsakalinga padam end in When does Phala become Phalam? In which Vibhakti? Prathama Vibhakti. Or Titiya Vibhakti. So it is Pratham. Oh, okay. So it is Prathama Vibhakti. Or Titiya Vibhakti. We have to figure it out. Then what will be the Pratipadikam? If Phala becomes Phalam, what becomes Shayanartham? Shayana. Then it will be Shayanam, no? So what is the difference between Phala and Phalam in just the Rupam? Phala is Pratipadikam. Phalam is Prathama Vibhakti Ekavachanam. That is fine. So what is the only difference in the Rupam between those two padas, Phala and Phalam? Makara, right? One has, other has no Makara. So the Pratipadikam has no Makara. The Prathama Ekavachanam will have a Makara. So now derive. Shayanam. How? I don't. Shayanartha.
शयनार्थ अस्तु महोदय शयनार्थ शयनार्थ add to convert the pratipadikam to prathama or ditiya vibhakti form. अस्तु महोदय but the question will be kimartham no mahodaya if it is shayanartham. So if it is kimartham, then it has to be chaturthi vibhakti no mahodaya. So that is not a. So when we have the artha padam, it is a little tricky. Kimartham iti prashtum shaknumaha yada kada avyayamapi bhavet. So it is not clearly defined. We cannot just look at artham or artha and say it is only chaturthi vibhakti or prathama vibhakti. It can be sometimes avyayam also. So kosha is our only guide to help determine which vibhakti it is. But like people, for me, if I see ashayanaya, panaya, vasase, everything is chaturthi vibhakti. So I will think shayanartham is also chaturthi vibhakti default. So how to clarify it? How to clarify? Kosha will clarify. Astu. अत्रापि प्रथमा विभक्ति इति अस्ति वा न वा अहमपि It is given shayanartham prathama ekvachanam napumsakalinga. तत्र दीयते अहं पश्यामि अव्ययमपि whatever is in the kosha. I'm sure whoever prepared this slide looked in the kosha and found out it was prathama ekavachanam, but it could be sometimes avyayam also, and then you can ask kimartham. Astu. Agre. वाससे सकारान्त नपुंसकलिङ्गः चतुर्थी एकवचनं वासस् शब्दः वस्त्रम्. वासस्य इति प्रातिपदिकं वा? अस्तु. So what are the chaturthi vibhakti rupas of vasas? वाससे वासोभ्यां वासोभ्यः. प्रथमा विभक्ति रूपाणि कानि? वासः वाससि वासांसि. वासांसि. Where else do we see vasamsi? मनांसि. Manaha, manasi, manamsi. Uttamam. But the padam vasamsi. Bhagavad Gita. Vasamsi jirnani. Vasamsi jirnani. Gayatu kopi gayatu. Vasamsi jirnani yatha vihaya navani gृह्णानि. I can't remember. Naroparani. Naroparani. Vasamsi jirnaya yatha vihaya navamsi नवानि गृह्णाति naroparaणि. अर्थातः तदा विहाय वदतु. यथा विहाय I forget. वासांसि जीर्णानि यथा नरोपराणि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि. यथा विहाय जीर्णानन्यान् अन्याति संयाति नवानि देहि. नवानि देहि. उत्तमम्. अर्थः कः? अर्थः like वासांसि जीर्णानि means यः देह पुरातनः भवति, जीर्णः भवति, तदा नवीनवस्त्राणि धृत्वा again धारयति. आत्मा नूतनशरीरं धारयति. कथं? यथा मनुष्यः पुरातनं वस्त्रं त्यक्त्वा नूतनं वस्त्रं धारयति, तथा आत्मा अपि
पुरातनं शरीरं विहाय नूतनं शरीरं स्वीकरोति तत्र वासांसि जीर्णानि जीर्णानि वासांसि विशेषण विशेषभावः पुरातन पुरातनानि वस्त्राणि वासांसि इत्युक्ते वस्त्राणि उत्तमम् वल्कलम् वल्कलम् अकारान्त नपुंसकलिङ्ग प्रथमा एकवचन वल्कल शब्दः त्वक् वृक्षस्य त्वक् त्वक् इत्युक्ते that bark, tree bark. No, twak. Twak, that is one meaning, but what is twak in general? What is twak? Skin. Skin. Twacha, satyam. Twacha, twach. च अव्ययं नवधन मधुपान भ्रांत सर्वेन्द्रियाणां एकक्षणम् अधुपानन नवधनं मधुपान भ्रांत सर्वेन्द्रियाणां अकारान्त नपुंसकलिङ्ग षष्ठी बहुवचनं प्रातिपदिकं किम् नवधन मधुपान भ्रांत सर्वेन्द्रियः विसर्ग अस्ति वा सारी नो विसर्ग नास्ति महोदय सर्वेन्द्रिय नवधनम् इत्युक्ते नूतन धनं या नूतन वेति मधुपान भ्रांत अहंकारः व्यामोहं मधुपानम् इत्युक्ते लिकर् मदिरा भ्रांत व्यामोहः can I say भ्रान्तिः व्यामोहः भ्रान्ति कुत्र सर्वेन्द्रियाणाम् इत्युक्ते सर्वादि इन्द्रियाणां चक्षुर सर्व इन्द्रियाणां so that person is so drunk with the arrogance of the new wealth. It is not just in his words, it is not just in his behavior. Sarvendriyanam, everything from head to toe, he is arrogant. Tadartham. Avagatam? Am. Anantaram. अविनयम् अकारान्त पुल्लिङ्ग द्वितीया एकवचनम् अविनय शब्दः अविनीतम् और घमण्डं घमण्ड अनुमन्तुम् अव्ययं तुमुन् शब्दः स्वीकर्तुं न अव्ययम् उत्सहे उत् प्रातिपदिकं च उत् प्लस सह आत्मनेपदी शब्दः सहते क्रियापदमस्ति लट्लकार उत्तमपुरुषः सामान्यार्थ इष्यते अत्र धातुः उत्सः धातु उत्सः धातु वा उत् किम् अस्ति तत्र प्रिफिक्स् प्रिफिक्स् संस्कृते किम् कोऽपि वदतु उपसर्गः उपसर्गः उत्तमम् उत् इति उपसर्गः अस्ति सः धातोः आत्मनेपदी लट्लकार उत्तमपुरुष एकवचनरूपम् उत्सहे
अहं सहनं कर्तुं न इच्छामि न दुर्जनानां दुर्जनानाम् अकारान्त पुल्लिङ्ग षष्ठी बहुवचनं दुर्जन शब्दः दुष्टनराणाम् उत्तमम् अत्र पश्यन्तु उत्सहे इत्यस्य पर्यायपदमस्ति क्षमे क्षमा इति वयं दृष्टवन्तः क्षमा इति स्त्रीलिङ्गरूपम् अस्ति सहनशीलता इत्यर्थः तस्य लट्लकार उत्तमपुरुष एकवचनरूपं क्षमे इत्यस्ति वल्कलम् इत्यस्य पर्यायपदानि तरु त्वग् तरु इत्युक्ते तरुः वृक्षः संस्कृते प्रयत्नं करोतु वृक्षः नवधनमधुपान भ्रान्त सर्वेन्द्रियाणां ये नवां सम्पत्तिं प्राप्य मदिरां पीत्वा प्रमाद्यन्ति तेषाम् अस्तु अन्वय आकाङ्क्षाक्रमेण अन्वयं करोतु क्रियापदं न उत्सहे कः न उत्सहे अहं न उत्सहे किं न उत्सहे अनुमन्तुं न उत्सहे किम् अनुमन्तुं न उत्सहे अविनयम् अनुमन्तुं न उत्सहे केषाम् अविनयं दुर्जनानाम् अविनयम् अनुमन्तुं न उत्सहे कीदृशानां दुर्जनानां नवधनमधुपान भ्रान्त सर्वेन्द्रियाणां दुर्जनानाम् अविनयम् अनुमन्तुं न उत्सहे उत्तमम् द्वितीय धातुः अस्ति धातुः न क्रियापदम् क्रियापदम् अस्ति अस्ति इत्यस्य धातुः कः अस् धातु कम् अस्ति अलम् अस्ति किम् अलम् अलम् इति कीदृशं पदं what type of अव्ययम् so why did you say come alam when should you use come and when should you use kim किम् अस्ति if पुल्लिङ्ग अस्ति चेत् कम् उपयोगं करोमि अत्र कस्य विषये वयं पृच्छामः प्रश्नं अलम् अलम् इस् फैन् फलं विषये फलं नपुंसकलिङ्गम् अस्ति इति कारणात् वयं नपुंसकलिङ्गे किं पृच्छामः किम् अस्ति फलम् अलम् अस्ति कीदृश अशनाय किमर्थम् अस्ति अशनाय फलम् अलम् अस्ति अशनाय विभक्ति इत्यस्य विभक्तिः कस्मै किमर्थं can I say महोदय किमर्थम् I can't say वा कस्मै किमर्थं वक्तुं शक्नुमः चतुर्थी विभक्त्याम् अस्ति अतः कस्मै किमर्थं फलम् अलम् अस्ति तदपि वक्तुं शक्नुमः परन्तु अत्र चतुर्थी विभक्त्याम् अस्ति कस्मै इस् प्राबब्ली बेटर् किमर्थम् इस् नाट् राङ्ग् अनन्तरं द्वितीयं किम् अस्ति अलम् अस्ति किम् अलम् अस्ति तोयम् अलम् अस्ति कीदृशं तोयं स्वादु तोयम् अलम् अस्ति कस्मै
स्वादु तोयम् अलमस्ति पानाय स्वादु तोयम् अलमस्ति उत्तमम् तृतीय किम् अस्ति अलमस्ति श्रुति अपि शयनार्थं किम् अस्ति अलमस्ति किम् अलमस्ति किं वरद् स्त्रीलिङ्ग सो काः अलमस्ति क्षितिः अलमस्ति किमर्थं वै काः का अलमस्ति क्षितिः अलमस्ति किमर्थम् अलमस्ति शयनार्थम् अलमस्ति पुनः कस्मै किमर्थं पुनः किम् अलमस्ति वल्कलम् अलमस्ति कस्मै वल्कलम् अलमस्ति वाससे वल्कलम् अलमस्ति उत्तमम् अन्वयम् अशनाय फलम् अलमस्ति स्वादुतोयं पानाय अलमस्ति शयनार्थं क्षितिः अपि अलमस्ति वाससे वल्कलम् अलमस्ति च नवधनमधु तावदेव तत्र समापयतु प्रथमं वाक्यं द्वितीयं वाक्यं वदति द्वितीयं वाक्यं नवधन मधुपान भ्रान्त सर्वेन्द्रियाणां दुर्जनानाम् अविनयम् अनुमन्तुम् अहं न उत्सहे उत्तमम् उत्तमम् भवत्याः स्वयं पदानि उपयुज्य स्वयं तात्पर्यं वदतु कविः अत्र वदति नूतनं मदं नूतन धनस्य या नूतनधनस्य आगन्तुम् अहङ्कारं सर्वेन्द्रियाणां सन्ति ये दुर्जनानाम् अविनयम् अहं सहितुं न शक्नोमि मम प्रकृतिः सर्वं ददतः मम खादितुं फलं पर्याप्तं पातुं जलं पर्याप्तं निद्रार्थं भूमिः पर्याप्तं धर्तुं वृक्षत्वक् पर्याप्तम् अस्ति उत्तमम् उत्तमम् सर्वेभ्यः अवगतं वा सुभाषितं सुलभमेव किल महोदय एकं प्रश्नमस्ति शास्त्रार्थं we took as a प्रथमा विभक्ति शस्त्रार्थं शयनार्थं but आकांक्षा क्रमेण we took it as a चतुर्थी विभक्ति you are right. That must be a typo then. Yeah. कुत्र अस्ति कस्मै क्षितिः अलमस्ति अस्मै क्षितिः अलमस्ति शयनार्थं प्रायः it must be then it must be अव्ययम्
That is why I said whenever you have a pada that ends with artha, we have to look at the kosha to figure out whether it's an avyayam or some other padam. Aham društva shuddhim karomi. अन्ये प्रश्नाः सन्देहाः सन्ति वा? लक्ष्मी महोदय, सुलभमेव किल अन्वयरचना? अग्रिमसप्ताहे करोति वा? उत्तमम्। अस्तु, that concludes slide number 38. 39 इति पश्यामः। अत्र भगवद्गीता श्लोकद्वयमस्ति, सुभाषितद्वयमपि अस्ति। प्रायः एकमेव श्लोकं कर्तुं शक्नुमः अद्य। वयं कुत्र समापितवन्तः भगवद्गीता श्लोकानाम् अन्वयरचना? किम् अभवत् गतकक्षायाम्? अर्जुनः वदति, अहं अत्र अस्ति येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च न इमे अवस्थिता युद्धे प्राणां त्यक्त्वा धनानि च। ये जनाः अत्र प्राणान् धनानि च त्यक्तुम् उद्युक्ताः सन्ति, तेषां कृते अहं राज्यं भोगाः इच्छामि, भोगान् राज्यं भोगान् च सुखानि च इच्छामि। अनन्तरं सः पुनः वदति, कृष्णं पुनः वदति। सुधा महोदय, भवती पठतु। सुधा महोदय अस्ति वा? सा नास्ति। मधुमती, प्रशान्त् महोदय, अग्रिमसप्ताहे करोतु भवान्। मधुमती महोदय। एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महीकृते। पुनः एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महीकृते। उत्तममस्ति। सामान्यार्थं जानाति वा? महोदय। अस्तु, अहं वदामि। वदतु वदतु। Just that I don't want to kill. एतान् हन्तुं न हन्तुम् इच्छामि। हे मधुसूदन, हे मधुसूदन, एतान् न हन्तुम् इच्छामि। घ्नतः अपि। ओके, दिस् इस् अ नूतनं पदं त्यजतु। त्रैलोक्य राज्यस्य हेतोः किं नु महीकृते। अस्तु, चिन्ता नास्ति, अहं वदामि सामान्यार्थम्। अर्जुनः पुनः वदति, हे कृष्ण, अत्र एतान् ये बन्धुजनान् अहं मारयितुं न इच्छामि। घ्नतः अपि, यदि अहम् एव
Maritam asmi. Even if I am killed, then I don't want to kill etan bandhujanan. Aham na hantum ichchami. Trailokya rajyasya hetoho. Kimartham na hantum ichchami? यदि त्रैलोक्यराज्यम् अपि अहं प्राप्नोमि तदापि अहं तान् हन्तुं न इच्छामि. मही कृते किं हन्तुम् इच्छामि? So for the Triloka Rajyam also I'm not willing to kill these people. Why do you think I will kill them from Mahi Krute? Mahi ityukte? Bhumi. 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 Dharti. So why do you think I will be interested in killing them for just the Rajyam on this Bhumi? So I'm getting the Rajyam in Triloka, even then I'm not interested in killing them. Why would I kill them? Just for Bhuloka Rajyam. Iti Samanyarthaha. Padavichedam karotu. Etan na hantum ichchami. Gnatopi. Api, so it is gnata. When does the Gnataha. Gnataha api. Whenever you see this Avagraha Chinnam and the Okara, it is most likely there was a Visarga there and a Akara followed by an Akara. Gnataha api. Kidrushaha Sandhihi. Purvarupa sandhi. Kevalam Purvarupa Sandhi va? Visarga sandhi. Visarga sandhi. Sandhi. Kidrushaha Visarga Sandhihi. What type? Utvam. Visargasya. Visargasya Utvam. Anantaram? Gunasandhihi plus A. Anantaram? Then Purvarupa sandhi. Purvarupa Sandhi. So whenever you see an Avagraha Chinnam, most likely there is a Purvarupa Sandhi. Nataha api Madhusudana api Trailokya Rajasya hetoho. Ekameva padam. Trailokya. Ekameva padam. Yeah, it's a single, Rajasya hetoho kim nu mahi krite. Atra sandhi asti va? Anuswara sandhi. Anuswara sandhi. Don't forget that. Etan kidrusham padam. Etat plural. Prathama bahuvachana. Pratipadikam kim? Etat. Etad. Etat. Etat shabdasya prathama. What is the prathama vibhakti rupani of etad shabda? Etat. What is Etat the ete etan. Etani. It's not etan. Etat ete etani. Parantu atra etan asti. So, okay. Forget etad. Tad shabdasya prathama vibhakti rupani kani? Tattetani. Pullinge? Sahataute. Ditya vibhakti. Tam te tani. Sahataute. If you ask me all of a sudden, I'm trying to recall. Sahataute tam. Tam te
कोऽपि वदतु। ते ताः तं ते ताः तान् Tam ते tau tan. तं तौ तान् तौ तं तेन ताभ्यां तैः सः तौ ते तं तौ तान्. That is for tad shabda. If you add a in front of it, etan. एतान् So द्वितीया therefore it is बहुवचनं द्वितीया पुल्लिङ्गा द्वितीया बहुवचनम्. उत्तमम्. एतत् शब्दस्य द्वितीया बहुवचनम्. एतान् हन्तुम्. स्तुमुन् शब्दः हन्तुम् स्तुमुन् धातुः हन् धातु उत्तमम्. उत्तमम्. हन् धातोः तुमुन् प्रत्ययान्तरूपम्. इच्छामि. उत्तमपुरुषः प्रथमा एकवचनं धातुः कः? इष् धातु उत्तमम्. परस्मैपदी वा आत्मनेपदी वा किमस्ति? परस्मैपदी लकारः कः? लट्लकारः सारी लट्लकार. लट्लकार That's okay. That's why we are making you do this, so that you can have everything on your fingertips. Gnataha. What is the meaning of it? Killed. If I am killed. Handhatu. Gnataha. प्रत्ययान्तरूपम्. अकारान्त ज्ञत इति शब्दस्य प्रथमाविभक्ति एकरूपम् अस्ति ज्ञतः. आर्षप्रयोगः अस्ति अत्र. ज्ञतः मारितः. If I am killed. ಇದು कर्मणिक प्रत्यय महोदय or प्रत्यय. अहं ज्ञतः. Whether we use it as karmani or kartari is up to us, depending on the rules of the ta pratyaya. So if it is, when do we use the ta pratyaya in kartari and when do we use it in karmani? In karmani, when it applies to the prathama vibhakti. When कोऽपि स्मरति वा? कदा? कर्तरित गत्यर्थक. गत्यर्थक अथवा आकर्मकः धातुः. अकर्मक. When it is an akarmaka dhatu or when we are using it as a gatyartaka, then we use kartari. No chet karmani. so this is han is a akarmaka dhatu eva. No? Han akarmaka dhatu. Satyam. Mahodaya, isn't han a sakarmaka dhatu? I mean, somebody has to kill. Han is to die, right? Or to kill. Han to is die, to not kill. to kill. Kill. Satyam. Han dhatuhu akarmakah va sakarmakah va. Pashyamaha. To kill oneself is akarmaka. To kill somebody else is Why self is not karma padam va? Pashyamaha. Oh, I'm looking in the wrong place. Kshamata. कर्तरि परस्मैपदी हन् धातु. Ashtadhyayi will tell us. अष्टाध्यायी. सत्यम्.
To kill. Han is to kill. Sakarmaka. Has to be Sakar. Sakarmaka. Satya. अत्र आर्षप्रयोगः अस्ति. अहम् अग्रे वदामि इत्यस्य विषये. If you look at your Gita Pravesha book, it is given as something else. It is given as Chaturthi Vibhakti Rupam. We will speak about it. Let's finish this first, then I will speak about it. अत्र आर्षप्रयोगः इति स्वीकुर्मः. चतुर्थी विभक्ति रूपमपि उपयोगं कर्तुं शक्नुमः. अनन्तरं तस्य विषये किञ्चित् वदामि. अपि मधुसूदन कीदृशं पदमस्ति? अकारान्तपुल्लिङ्गः मधुसूदन. प्रथमा एकवचनं. प्रथमा वा? मधुसूदनः. मधुसूदन सम्बोधन. सम्बोधन प्रथमा एकवचनम्. अपि अव्ययं त्रैलोक्यराज्यस्य. त्रैलोक्यराज्य शब्दस्य षष्ठी एकवचनम्. उत्तमं. हेतोः. हेतोः is something like guru शब्दः. So गुरोः. कदा गुरोः अस्ति? In which vibhakti? So I have to say from the beginning. Vadatu. Give me a second. Vadatu. So guroho is guroho, gurubhyam, gurubhyaha, and guroho, guruvoho, gurunam. So it should be sashti here also. Guroho pratama. Gurusha, हेतु शब्दस्य षष्ठी एकवचनं. What is Guru Shabda in Panchami Vibhakti? Guroho api. So it can be Panchami or Shashti. We don't know at this point. Heto. Panchami or Shashti. Kim nu Mahi Krute. Kim. Kim is it's like the Phala Shabda, but the question form. So Prathama Vibhakti अथवा द्वितीया विभक्ति एकवचनं. किं केकानि किं केकानि. मही कृते. मही कृत शब्दस्य सप्तमी एकवचनं. एवं न. मही कृत् इत्यस्य तकारान्त महीकृत् शब्दमस्ति. तस्य चतुर्थी एकवचनरूपमस्ति. महीकृत् तकारान्तपदमस्ति. अस्तु. समयः अभवत्. वयमत्र समापयामः. श्वः कुर्मः. श्वः अपि कक्षा भविष्यति. ये आगच्छन्ति आगन्तुं शक्नुवन्ति आगच्छन्तु. अस्तु. टुमारो. मधुमती महोदय श्वः करोति वा भवती? आं महोदय, प्रयत्नं करोमि. श्वः आगच्छन्तु कृपया. We have 3 more Bhagavad Gita shlokas and I think 3 more Subhashitas left. We will try to finish by next week and wrap it up. And then we'll have the Pariksha 3rd week of May. And I got the confirmation from the other 2 teachers about the syllabus. The Sandhis, Shatru, Shanach, Sati Saptami, Subhashitas, whatever we studied, and the Bhagavad Gita shlokas, whatever we studied. Only, and that's all.
अस्तु समापयामः वा? श्वः मेलिष्यामः। रीटा महोदय मङ्गलश्लोकं करोतु कृपया। सर्वे म्यूट् मध्ये भवन्तु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः। धन्यवादः महोदय। धन्यवादः। धन्यवादः We will meet महोदय। tomorrow same time.